सर्वेभ्यः स्वागतम्। येनाक्षरसमां नादमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं मुक्तं तस्मै पाणिनये नमः। येन धूता गिरः विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिम् पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। आदौ अभ्यासं कुर्मः. Those who would like to practice, kindly raise your hand. Hemavati Shankar Bhagini. Namaste Mahodaya. I Namaskara. only Parayanam. I have not done Kantasthina Krutavati. Only Parayanam. Okay? Okay. Astu. Namaste Mahodaya. From which sutra? Atha Paniniya Sutra From which Pate. sutra Bhagini? Which sutra? Probably the last. I had read till I think 80 or something previously. Okay. Then you can start from 81. Okay. 81. Krayadibhyashna stanbuskun kunbhyashnushcha halashnasanajhau chandasi shaya japi vyatyayo bahulam lingyasishyanga karmavat karmana tulya kriyaha tapastapah karmakasyaiva न दुहस्नुनमां यक्षिणौ कुशिरजोः प्राचांस्यन् परस्मैपदं च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यत्तव्यानीयरः अचोयत् पोरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्या गर्ह्यपणितव्यानिरोधेषु स्क्रॉल करोति वा अलं वा? Alam Bhagini. धन्यवादः. Itra Shrikant. Itra Shrikant Bhagini. अहं न अन्म्यूट् कर्तुं शक्तवती. होस्ट् एव कर्तुम् अलौ करोति इति मेसेज् आगतः तत्र. अस्तु. एकाधिकशततः किल महोदय? अवद्यपण्यवर्या गर्ह्यपणितव्यानिरोधेषु वह्यङ्करणम् अर्यस्वामि वैश्ययोः उपसर्या काल्या प्रजने अजर्यं सङ्गतम् वतः सुपिक्यश्च भुवो भावे हनस्तच येतिस्तुषा स्मृदृजुषः क्यप् मृदुपदाच्चाक्लपि श्रुतेः ईचखनः भृयों संज्ञाया मृजेर्विभाषा राजसूय वृषोद्य रुच्य कुप्य पुष्टपच्याव्यत्याह विद्यो नद्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय 115 Sutram. विद्योद्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय जित्या मुञ्जकल्कहलिषु प्रत्यभिभ्याङ्ग्रहेश्छन्दसि पदास्वैर्
पदास्वैरिबाह्यापक्ष्येषु च विभाषा कृवृषोः युग्यं च पत्रे अमावस्यदन्यतरस्यां छन्दसि निष्तर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्यखन्यकान्य देवयज्ञापृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रडानि ऋहलोर्ण्यत् अलं भगिनि होरावश्य अलमलं धन्यवादः सोनिया भगिनि नमस्कारः। आसु युवापि रापि लापिस्त्र लापित्रापि चमाश्च आनायो नित्ये प्रणायो सम्मतौ पायसन्नाय निकाय धान्यमानहविर्निवास सामिद्धेनिषु क्रतौ सामिधेनीषु सामिधेनीषु ओके क्रतौ कुण्डपाय सञ्चय्यौ अग्नौ परिचयोपत्य सम्मूह्याः चित्याग्निचित्ये च नृवुल्तृचौ नन्दिग्रहिपच्चाभ्योऽल्युन्नियचः इगुपथाज्ञाप्रीकिरः किरः आतश्चोपसर्गे पाघ्राध्माद्धेदृशः अनुपसर्गाल्लिम्पबिन्दधारि पारिवेद्युदेजि चेति सातिसाहिभ्यश्च ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्यो नः स्याद्व्यथाश्रुसंसृवती नवसावहृलिश्लिष एकं क्षणं तत्र स्याद्व्यथाश्रु संस्रवति इति नास्ति संस्रवति स्याद्व्यथाश्रुसंसृवती नवसावहृलिश्लिष तत्र नवसा इत्यत्रापि सकारद्वयं नास्ति. there is no doubling effect there. Oh. It is just navasa. It is not navassa. Again. Syadvyadhasru samsrvati vasavahr vasa. This is dirgha. Navasavahr. It's okay. Samsrvati navasavahr. It's okay. Tell me again, one more. You tell me, please. Samsrvati. Yadvyadhasru samsrvati navasavahrilihashlishaśvasascha. Syadvyadhasru samsrvati navasavahrilihashlishaśvasascha. Dunyoranupasarge. अलं भगिनि अलमलं धन्यवादः धन्यवादः सम्यक् सन्दालपद्मावती भगिनि एकं क्षणं सोनिया भगिनी एतत् समापयतु केवलं 10 सूत्राणि सन्ति सन्दालपद्मावती भगिनी अन्यत् ददातु Sonia Bhagini, you can continue. There are just another 7 sutras. Okay. Dunyoranyupasarge vibhasha grahaha gehe kaha silpinisvun gasthakam nyutcha hascha vrihikalayoho prusrulvah samabhiharevun ashishicha प्रत्ययो मुंडविदाम दीपजनक्रियादिभ्यो अवद्ययुग्यं च स्याद्वायाधादश धन्यवादः
सन्ध्यालपद्मावती भगिनी, फ्रम् वेर् डु यु वाण्ट् टु स्टार्ट्? Wherever I get. कुत्र अहं न जानामि। अस्तु, तर्हि अशीतितः वद। अशीतिः वदामि वा? अशीति, एकाशीति। एकाशीतिः वा? महोदय, अहं प्रथमतः वदामि वा? एकवारं न वा? एकं क्षणं ददामि भगिनि। त्रिपुरसुन्दरी भगिनी आगच्छामि। क्र्यादिभ्यः श्ना स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुश्नुश्च हलःश्नाशाञ्जौ छन्दसि शाय जपि व्यत्ययो बहुलं लिङ्ग्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्नु नामं यक्षिणौ ऋषिराजोपाचांशन् परस्मै पदं च धातोः तत्रोपपदं सप्तमीस्थं पृतातिं वा स्वरूपो स्त्रियां कृत्याः तव्यनीयरः अचो यत् तव्यनीयरः अचो यत् पोरदुपधात् सखि सहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्या गर्ह्यपणितव्या निरोधेषु वह्यं करणम् अर्यस्वामि। धन्यवादः। धन्यवादः। मुत्तुलक्ष्मी भगिनी। नमस्कारः। सम्पूर्णं कण्ठस्थीकृतं, किन्तु सम्यक् कृतं वा न वा इति न जानामि। यावत् शक्यं कृतम्। अस्तु, तर्हि अहम् आगच्छामि एकं क्षणम्। अन्यान् समाप्य भवत्याः कृते आगच्छामि। अयान् महोदय न श्रुतम्? Hello, am I audible? Yes. Actually, last time I memorized till 21. Now I have memorized till 41. So can I start from 1 to 41? You have memorized till 41, is it? Yeah. And last week I did till 21. So okay, did I then start from the okay. beginning? You can start from 21 onwards. Just a minute. I will ask Tripura Sundari Bhagini and then come to you. Okay. Tripura Sundari Bhagini. हरि ओम् महोदय। हरि ओम्। अथ तृतीयोऽध्यायः। अतः प्रथमः पादः प्रत्ययः परश्च आद्युदातश्च अनुदातौ सुप्पितौ कुप्तिज किदभ्यः सन् मान् भदधानशान्भ्यो दीर्घाश्चाभ्यासस्य धातुः कर्मण समानकर्तृकादिच्छायां वा सुप् आत्मनः क्यच काम्यश्च उपमानाधाचारे कर्तुः क्यं सलोपश्च वृषादिभ्यो भुव्यश्चेर्लोपश्च हलः लोहितादिडादिभ्यः क्यश कष्टाय कर्मणे कर्मणो कष्टाय क्रमणे कर्मणो रोमन्तः तपोभ्यां वर्तिच्छरोः वा भाष्पोष्माभ्यामुद्वमने शब्दवैरकलाहभ्र कन्वमेधोभ्यकरणे सुखादिभ्यः पुनः एकं क्षणं। शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे। अस्तु महोदय। शब्दवैरकलाहाभ्र कन्वमेधेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश् चित्रङ्क्यच उच्चपाण्ड चीवरान्निङ् मुण्डनिश्लश्ल। अस्तु महोदय, धन्यवादः। सम्यक् उक्तम्। अयान् महोदय। Can I start? Yes.
नित्यं भौतिकेतौ रूपसद चर जप जप दह दश मृत्यो भावदर्भाभ्याम् सत्यापाश रूप वीनमतुलश्लोक लोमत्वच वर्ण वर्ण चिन्ह चिरादित्यवञ्च हेतुमपि च कान्वादिभ्यो यत् कान्वादिभ्यो यत् रूपरुचि आयः वितेयं कम्युनिम् आयादया आर्थधातुकेव सनाद्यं तथा तवः स्यतासि अनाद्यन्ताधातवः सनाद्यन्ताधातवः स्यतासि विमुखोः सिद्धहुलं लेति पास् प्रत्ययादा ममन्त्रे लिटि इजादेश गुरुमतो विमुक्षः दयायास्तस्य उषविदजाभ्युन्यतरस्यां ह्रीं भृगां तिरश्च क्रीञ्चानुप्रयुज्यते विदां कुर्वन् त्विद्यन्यतरस्याम् सम्यक् धन्यवादः धन्यवादः सुब्बराव महोदय महोदय from 41 or 42? you can start from 41. 42 sir? 41. 41. Vidang kurvantvityenyatarasyam abhyas sadayam prajanayam chikiyam ramayamakaha pavayam kriyadvidamakraniti chandasi Srilungi Shlesich Shala Yugupadha Dhanitah Ksa Slesha Alingane Nadrushaha Nishridru Srubhya Kartari Chang Screen over you can Vibhasha Detshyoh Gupechamdasi nonayati dvanayatye layatyar dayatibhyaha asya tivakti khyatibhyong lipisicha vascha atmane padeshvanyatarasyam pushadidjuta drulida pushadidyutad Ushadidyuta dilyuditaha. What sir? Ushadi dyuta liditaha. Pushadidyuta I am not able to. Gliditaha. So there are 3 letters in this part. Yes, sir. So one is the, then is ya, then you have the swara l. Ru. L. It is not l.
अ आ इ ई उ ऋ ऋ ल रू सर पुषादिद्युताद् पुषादिद्युताद् ऋति दितः परस्मैपदेषु ओके सर you need to practice that. That's सर्तिशास्त्यर्तिभ्यश्च हरितो वा irito va. इरितो sorry sir इरितो वा ध्रुव स्तंभ मृचु ग्रुचु ग्लुंचु सिभ्यश्च क्रू मृ द्रु रू इभ्यच्छन्दसि चिन्ते पदः दीपजनबोध पूरितायिभ्योऽन्यतरस्याम् धन्यवादाः. ओके सर ओम उमामहेश्वर महोदय. महोदय नमस्कार. एकनिमिषं जानकी अत्र अहम् 81 तः 100 पर्यन्तम्. अस्तु अस्तु महोदय. उमामहेश्वर महोदय. महोदय श्रूयते वा? सम्यक् श्रूयते? श्रूयते, सम्यक् श्रूयते. 61 किल? ओम श्री गुरुभ्यो नमः. दीपजनबुधपूरितायिभ्योऽन्यतरस्याम् अथ कर्मकर्तरि दुःखच्च न रुधः तपोनुतापे च चिन्भावकर्मणः सार्वधातुके यत् तत्तरे शप् दिवादिभ्यस्यन् वाभ्राशभ्राशभ्रमुक्रमुक्लमुत्रसित्रटिलषः यशोनुपसर्गात् पुनः एकं क्षणं. वाभ्राशभ्राश पुनः. वाभ्राशभ्राशभ्रमुक्रमुक्लमुत्रसित्रुटिलषः. सम्यक् वा? सम्यक्. यशोनुपसर्गात् संयसच्च स्वादिभ्यः स्नुवः श्रुवः सृच नक्षोऽन्यतरस्याम् तनूकरणे तक्षः रुदादिभ्यः स्यः रुदादिभ्यः स्नम तनादिकृभ्यः उः जिन्विकृण्वयोरच क्रादिभ्यस्न महोदय. धन्यवादाः. जानकी राजाराम भगिनी. नमस्ते महोदय. क्रियादिभ्यश्न स्तन्भु स्तुन्भु स्कन्भु स्कुन्भु स्कुञ्भ्यश्नश्च हलश्नशानजौ छन्दसि शाय जपि व्यत्ययो बहुलं लिङ्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्नु नमां यक्षिणौ कुशिरजोः प्राचांश्यन् परस्मैपदञ्च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यत्तव्यानीयरः अचो यत् पोरधुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे. नमस्ते महोदय. पठामि वा इतः परं? कण्ठस्थी एतावत् पर्यन्तमेव. अस्तु, तर्हि आरम्भे. अस्तु महोदय. नमस्ते. नमस्कारः. राघवेन्द्रराव महोदय. नमस्ते महोदय. नमस्कारः. द्वितीयपादं पठामि वा? द्वितीयपादं वा? तर्हि एकं क्षणम्. अखिला शेषाद्रि भगिनी. नमस्ते महोदय. नमस्कारः. महोदय सम्पूर्ण पादं कण्ठस्थी कृतवती पूर्वमेव. एवं वा? तर्हि एकं क्षणं. ये कण्ठस्थी कृतवन्तः इदानीं श्रीविद्या अस्ति, भवती, मुत्तुलक्ष्मी भगिनी, तिस्रः सन्ति. अस्तु, तर्हि एताः पृष्ट्वा अनन्तरं राघवेन्द्रराव महोदयः
द्वितीयपादं वक्तुं शक्नुयात्। महोदय श्रीकृतिनारायण वयमपि कण्ठस्थीकृतवन्तः महोदय। पूर्णं पूर्णं कृतवन्तौ वा? न पूर्णं न कृतवन्तः किन्तु कियत् पर्यन्तं कृतम्? 80% कण्ठस्थी। तर्हि भवन्तौ आदौ वदताम्, एकषष्टितः वदताम्। महोदय सा पूर्वकक्षायां 20तः 40 पठितवती, अहं न पठितवान्, अतः अहं 20तः 40 मया पठनीयम्। तद्भवतु, एकषष्टितः उभावपि इदानीं वदतः। अस्तु। दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुकीयक कर्तरिषप दिवादिभ्यश्यन् वाभ्राशभ्लाशभ्रमुक्तमुत्तसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुचाम् अक्षोऽन्यतरस्याम् तनूकरणे तक्षः तुदादिभ्यश्शः ऋधादिभ्यश्शम् तनादिकृन्भ्य उः झिन्विकृन्भ्यो रच क्रियादिभ्यश्शः एकं किम् उक्तं? क्रियादिभ्यश्ना तावदेव अलम्। श्रीकृते मया अति दीपजनबुध ततः एव दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्म कर्तरि दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुकेयक कर्तरिषप दिवादिभ्यश्यन् वाभ्राशभ्राशभ्रमुक्रमुक्लमुत्रुटिरसः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोऽन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्शः रुधादिभ्यश्नं तनादिक्रिंभ्य उः धिन्विकृन्यो रच क्रियादिभ्यश्ना। मस्तु। अस्मिन् सप्ताहे पूर्णतः कण्ठस्थीकुरुताम् उभावपि श्रीकृतिः नारायणश्च। अस्तु महोदय। इदानीं मुत्तुलक्ष्मी भगिनी प्रारभ्यत। प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिज्किद्भ्यः पुच्छभाण्डचीवराण्णिं मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्तेभ्यो णिच धातोरेकाचो क्रियासमभिहारे यं धातोरेकाचो हलादेः क्रियासमभिहारे यं धातोरेकाचो हलादेः क्रियासमभिहारे यं नित्यं कौटिल्ये गतौ लिम् आममन्त्रे लिटि प्रत्ययादाममन्त्रे लिटि कास् प्रत्ययादाममन्त्रे कास् प्रत्ययादाममन्त्रे लिटि वा? आम् सम्यक्।
कास् प्रत्ययादाममन्त्रे लिटि इजादे गुरुमतो नृच्छः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां भीह्रीभ्रुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयाञ्चिकयां रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसे च्लिलुङि च्लेस्य इरितो वा इरितो वा जृस्तम्भुं मृचुं लुचुग्लुचुग्लुचुग्लुञ्चुष्विभ्यश्च कृमृद्रुरुहिभ्यश्छन्दसि चिन्ते पदः हननः हनः च खनः न श्रुतं महोदय च वा च खनः ओ ईच खनः भ्रियोसंज्ञायां मृजेर्विभाषा राजसूयसूर्यमृषोद्यरुच्य कुप्यकृष्टपच्छाव्यथ्याः अस्तु अलम् धन्यवादाः सम्यक् अभ्यस्तम् इतोपि अभ्यासः करणीयः धन्यवादः अस्तु अखिला शेषाद्रि भगिनी नमस्ते महोदय वदस्सु पिक्यप् च पदसु पिक्यप् च भुवो भावे हनस्त च एतिस्तुषा रुद्रजुषः क्यप रुदुपधाच्चाक् ण्यत् हलोर्ण्यत् हलोण्यत् पोरदुपधात् तत् यत् एतत् ण्यत् हलोर्ण्यत् हलोर्ण्यत् ऋतु हलोर्ण्यत् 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 पोरदुपधात् You are telling acho yat poradupadaat. Haloornyat. हलोर्ण्यत् हलोर्ण्यत् अस्तु अमावस्यदन्यतरस्याम् अमावस्यदन्यतरस्यां छन्दसि निष्ठत्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्यदेव कन्यकान्यदेवयज्ञा पृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रणानि हलोर्ण्यत् पोरदुपधात् शकिस् हलोर्ण्यत् होरावश्यके आसुयुवपिरपि लपित्रपि चमश्च आसुयुवपिरपि लपित्रपि चमश्च आनाज्यो नित्ये आनाय्यो नित्ये प्रणाय्यो सम्मतौ पाय्य सप्तमीस्थं हृदत्तिं वासरूपो स्त्रियां कृत्याः तव्यतव्यानि यरः अचोयत् पोरदुपधात् शकिसहोश्च
गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्यागर्ह्यपणितव्या निरोधेषु वह्यङ्करणं हर्यस्वामि वैश्ययोः श्रुवश्र च महोदय श्रुवश्र च श्रुवश्रुच अक्षोण्यतरस्यां तनूकरणे तक्षः दधात्योर्विभाषा दधात्योर्विभाषा ज्वलिति कसन्तेभ्यो नः स्याद्यथाश्रसंस्रवतीर्णवसा वहृलिहश्लिषश्वसश्च दुन्योरनुपसर्गे विभाषाग्रहः अलं भगिनि अलं अस्तु धन्यवादाः श्रीविद्ये धन्यवादः धन्यवादाः श्रीविद्या अस्ति वा श्लेष आलिङ्गने श्लिशालिङ्गने न दृशः निःशुद्रुसृभ्यः कर्तरि च विभाषाधेक्ष्योः उपेश्छन्दसि नो नयति ध्वनय पदः ते पदः तिण्ते पदः ते पदः दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्म कर्तरि रुहश्च नुः नुः I think he said. स्वादिभ्यश्नुः ह्यश्नुः श्रुवश्च च अक्षोण्यतरस्याम् तनूकरणे तक्षः छन्दसि छन्दसि Should we start from Chandasi or end with Chandasi? anything is okay. Ending, is there any Chandasi in this pada? I think there are Chandasi. Wherever you find Chandasi, tell. छन्दसि निष्ठत्य देवभूय प्रणीयोन्नीयोच्छिष्यमर्यस्तर्याध्वर्य कन्यकान्यदेवयज्ञातुच्छ प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रीणानि गृहलोर्ण्यत् अस्तु अनन्तरम् अन्यत् छन्दसि अभ्युत्सादयां प्रजनयाञ्चिकयां रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसि श्लिलुङि श्लेषित् नेक्स्ट छन्दसि there is one sutra starting with Chandasi. Said that already. You have told only one. There is another sutra. Okay. Halashnasanachau. रसिषाय च व्यत्ययो बहुलं लिङ्ग्या Okay. शिष्यं Next Chandasi. There are, I think, 2 or 3 more.
रुहिभ्यश्छन्दसि छन्दसि पुनः वदतु कृञ्जद्रुहिभ्यश्छन्दसि कंटिन्यू चिन्ते पदः ओके दीपजन नेक्स्ट छन्दसि there are two more छन्दसि गुपेश्छन्दसि and प्रत्यपिभ्यां ग्रहेश्छन्दसि ओके धन्यवादाः practice will end come okay अस्तु द्वितीयपादस्य राघवेन्द्र महोदय महोदय अतः पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः कर्मण्यण् वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिक्यः गोपाष्टक हरतेरनुद्यमने गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्ठः भिक्षासेनादायेषु च पुरोग्रतोऽग्रेषु सर्ते पूर्वे कर्तरि पुरोग्रतोऽग्रेषु सर्तेः पूर्वे कर्तरि कृयो हेतुताच्छील्यानुलोम्येषु दिवाग्वात् अलम् धन्यवादाः now we'll start with the पाठ स्नेहा अस्ति वा स्नेहा स्नेहा सा सुप्तवती इति मन्ये अस्तु विहान् अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः कर्मण्यण् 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 वावामश्च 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 आतोनुपसर्गेकः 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 सुपिस्थः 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 तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः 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 समिख्यः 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 गापोष्टक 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 हरतेरनुद्यमनेच् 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 वयसि च वयसि च वयसि च आङ्गिताच्छील्ये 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 अर्हः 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 स्तम्भकर्णयोरमिजपोः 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 शमिधातोः संज्ञायाम् शमिधातोः संज्ञायाम् शमिधातोः संज्ञायाम् अधिकरणे शेतेः अधिकरणे शेतेः अधिकरणे शेतेः
चरेष्टः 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 भिक्षासेनादायेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि पूर्वे कर्तरि कृञो हेतुताच्छील्यानुलोम्येषु क्रियो हेतुताच्छील्यानुलोम्येषु क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्कारान्तानन्तादिबहुनान्दी दिवा विभानिशा प्रभा भास्करान्तानन्तादिबहुनान्दी दिवा विभानिशा प्रभा भास्करान्तानन्तादिबहुनान्दी किं लिपि लिपि बलिभक्तिकर्तृचित्रक्षेत्रसङ्ख्या जङ्घा बाह्व हर्यत्तद्धनुररुषु लिपि किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघ बाह्वहर्यत्तद्धनुररुषु किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्यत्तद्धनुररुषु दिवा विभानिशा प्रभा भास्कारान्तानन्तादिबहुनान्दी किं लिपि लिपि बलिभक्ति कर्तृचित्रक्षेत्रसङ्ख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु दिवा विभानिशा प्रभा भास्करान्तानन्तादिबहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्यत्तद्धनुररुषु दिवा विभानिशा प्रभा भास्करान्तानन्तादिबहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्यत्तद्धनुररुषु कर्मणि भृतौ कर्मणि भृतौ न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु शम्बशकृतोरिन् स्तम्भशकृतोरिन् हरतेर्धृतिनाथयोः पशौ हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मम्भरिश्च फले ग्रहिरात्मम्बरिश्च छन्दसि वनसनरक्षिमथाम् छन्दसि वनसनरक्षिमथाम् एजेः खश एजेः खश नासिकास्तनयोर्ध्माधेटोः नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च नाडीमुष्ट्योश्च उदिकूले रुजिबहोः उदिकूले रुजिवहोः वहाभ्रेलिहः वहाभ्रेलिहः परिमाणे पचः परिमाणे पचः मितनखे च विध्वरुषोस्तुतः असूर्यललाटयोर्तृषितपोः
असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं वदपाणिन्धमाश्च उग्रं पश्येरं मदपाणिन्धमाश्च उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदः खच प्रियवशे वदः खच प्रियवशे वदः खच द्विषत्परयोस्तापेः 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 वाचियमो व्रते वाचियमो व्रते वाचियमो व्रते स्फुः सर्वयोद्धारिसहोः पूः सर्वयोर्दारिसहोः पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीषेषु कषः सर्वकूलाभ्रकरीषेषु कषः सर्वकूलाभ्रकरीषेषु कषः मेघर्तिभयेषु कृञः मेघर्तिभयेषु क्रियः मेघर्तिभयेषु क्रियः क्षेमप्रियमद्रेञ्च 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 आशिते भुवः करणभावयोः आशिते भुवः करणभावयोः आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः संज्ञायां भृतृवृजिधारिसहितपिदमः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च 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 अन्तात्यन्ताध्वदूरपारसर्वानन्तेषुडः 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 आशिषिहनः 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 अपेक्लेशतमसोः अपेक्लेशतमसोः अपेक्लेशतमसो पुनः वदतु अपेक्लेशतमसोः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः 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 लक्षणे जायापत्योष्टक लक्षणे जायापत्योष्टक लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च अमनुष्यकर्तृके च अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि पाणिघताडघौ शिल्पिनि पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वत्वौ क्रियः करणेक्षुन् आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वत्वौ क्रियः करणेक्षन् आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वत्वौ क्रियः करणेक्षन् कर्तरि भुवः कृष्णुच्छुकचौ खुखयौ कर्तरि भुवः खिष्णुच्छुकयौ कर्तरि भुवः खिष्णुच्छुकयौ स्पृशोऽनुदके क्विन् स्पृशोऽनुदके क्विन् स्पृशोऽनुदके क्विन् ऋत्विग्दध्रिक्स्रग्दिगुष्णिगञ्चुयुजिकृञ्चाञ्च ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिकृञ्चाञ्च ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिकृञ्चाञ्च यदादिषु दृशो नालोचने कञ्च त्यदादिषु दृशो नालोचने कञ्च त्यदादिषु दृशो नालोचने कञ्च तत्सोद्विषद्रुहदुहयुजविदभिदत्
सत्सुद्विषद्रुहदुहयुजविदभिदच्छिदजिनीराजामुपसर्गे पिक्विप् सत्सुद्विषद्रुहदुहयुजविदभिदच्छिदजिनीराजमुपसर्गे पिक्विप् सत्सुद्विषद्रुहदुहयुजविदभिदच्छिदजिनीराजमुपसर्गे पिक्विप् भजोन्विः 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 छन्दसि सहः छन्दसि सहः छन्दसि सहः वहश्च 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 कव्यपुरीशपुरीष्ये शून्युट् कव्यपुरीशपुरीष्ये शून्युट् कव्यपुरीशपुरीष्ये शून्युट् हव्येनन्तः पादम् हव्येनन्तः पादम् हव्येनन्तः पादम् जनसनखनक्रमगमोविट् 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 अदो नन्ने अदो नन्ने अदो नन्ने क्रव्ये च क्रव्ये च क्रव्ये च दुहः कब्भश्च दुहः कब्घश्च दुहः कब्घश्च मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् अवेयजः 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 विजुपेच्छन्दसि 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 आतो मनिन् क्वनिभ्वनिपश्च आतो मनिन् क्वनिभ्वनिपश्च आतो मनिन् क्वनिभ्वनिपश्च अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते क्विप्च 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 स्थः कच स्थः कच स्थः कच सुप्यजातौ निनिस्ताच्छील्ये सुप्यजातौ निनिस्ताच्छील्ये सुप्यजातौ निनिस्ताच्छील्ये कर्तर्युपमाने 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 व्रते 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 बहुलमाभीक्ष्ण्ये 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 मनः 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 आत्ममानेकश्च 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 भूते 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 करणे यजः करणे यजः करणे यजः कर्मणि हनः कर्मणि हनः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु क्विप् ब्रह्मभ्रूणवृत्रेषु क्विप् ब्रह्मभ्रूणवृत्रेषु क्विप् बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु कृञः सुकर्म पापमन्त्रपुण्येषु क्रियः सुकर्म पापमन्त्रपुण्येषु क्रियः सोमे सुयः सोमे सुयः सोमे सुयः अग्नौ चेः अग्नौ चेः अग्नौ चेः कर्मण्यज्ञाख्यायाम् कर्मण्यज्ञाख्यायां कर्मण्यज्ञाख्यायां कर्मणि निविक्रियः कर्मणि निविक्रियः कर्मणि निविक्रियः दृशे क्वनिप् दृशे क्वनिप् दृशे क्वनिप् राजनियुधिकृञः राजनियुधिक्रियः राजनियुधिक्रियः सहे च सहे च सहे च सप्तम्याञ्जनेर्डः सप्तम्यां जनेर्डः सप्तम्यां जनेर्डः पञ्चम्यामजातौ
पञ्चम्यामजातौ उपसर्गे च संज्ञायाम् उपसर्गे च संज्ञायाम् अनौकर्मणि अनौकर्मणि अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते अस्तु धन्यवादाः। एतेन अस्याः कक्षायाः उपसंहारं कुर्मः। मुत्तुलक्ष्मी भगिनी किमपि प्रष्टव्यमस्ति वा? आं महोदय, तत्र विंशतितमसूत्रे किं लिपि इति वक्तव्यं वा किं लिपि इति वक्तव्यं? मह्यं तु किं लिपि इत्येव पाठः समभवत्। किम् इत्येव शब्दः, परं किं लिपि इति अपि वक्तुं शक्यते इति मन्ये। पुस्तकेषु मया यानि यानि पुस्तकानि दृष्टानि तेषु सर्वेषु किं लिपि इत्येव दत्तं। न जाने आडियो मध्ये अपि किं लिपि इत्येव स्यात्। तत्र सकृत् पश्यामः आडियो मध्ये किम् अस्ति। आडियो मध्येपि किं लिपि इत्येव अस्ति, तदेव अनुसरामः। मह्यमपि पाठः तथैव जातः, किं लिपि मकारः एव। धन्यवादः। धन्यवादाः सर्वेभ्यः धन्यवादाः। येनाक्षरसमां नादमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। श्वः पुनः मेलिष्यामः। धन्यवादाः महोदय। धन्यवादाः।